इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः ललितमोहनः तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना गृहमन्त्रिणा अमितशाहेन च काकोरी रेलकाण्डस्य शतवर्षपूर्त्यवसरे क्रान्तिकारिभ्यः श्रद्धाञ्जलिः समर्पितः। वायुसेनायाः प्रमुखः ए.पी. सिंह प्रोक्तवान् यत् सिन्दूराभियानावधौ भारतीयवायुसेनया पाकिस्तानस्य 5 युद्धविमानानि ध्वस्तानि। भारतस्य रक्षानिर्यातः गतवर्षे 23,000,कोटिरूप्यकाणि सञ्जातम्। आगामिषु 3 वर्षेषु द्विगुणी भविष्यति इत्यनुमीयते। प्रधानमन्त्रिणा नरेन्द्रमोदिना श्रावणपूर्णिमायाः शुभावसरे विश्व संस्कृत दिवसस्य समेभ्यः देशवासिभ्यः शुभकामनाः प्रकल्पिताः। अपि च भ्रातृभगिन्योः उत्सवः रक्षाबन्धनम् अद्य अशेषे हि देशे पारम्परिकोत्साहेन हर्षोल्लासेन च अनुष्ठीयते। अथ वार्ताः विस्तरेण। उत्तरप्रदेशे अद्य काकोरी रेलकाण्डस्य वर्षपूर्त्यवसरे विभिन्नाः कार्यक्रमाः आयोजिताः। उत्तरप्रदेशस्य मुख्यमन्त्रिणा योगी आदित्यनाथेन घटनेयं वीरताया गाथात्वेन प्रतिपादिता। सहैव नागरिकाः च राष्ट्रप्रथमः इत्यनया भावनया प्रेरिताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना गृहमन्त्रिणा अमितशाहेन च काकोरी रेलकाण्डस्य शतवर्षपूर्त्यवसरे क्रान्तिकारिभ्यः श्रद्धाञ्जलिः समर्पितः। प्रधानमन्त्री नरेन्द्रमोदी श्वः कर्णाटकस्य एकदिवसीययात्रायै गमिष्यति। अत्रावसरे श्रीमोदी बेङ्गलूरुनगरस्य के.एस्.आर्. रेलस्थानके 3 वन्दे भारत द्रुतरेलयानेभ्यः हरिपताकां प्रदर्शयिष्यति। अवधेयास्पदमिदं यत् एतेषु रेलयानेषु बेङ्गलूरुतः बेलगामं यावत्, अमृतसरात् माता वैष्णोदेवी कटरां यावत् तथैव नागपुरतः पुणेनगरं यावत् गम्यमानानि रेलयानानि सन्ति। इतः परं सः बेङ्गलूरुनगरे मेट्रोयानस्य येलो लाइन् इति पीतवर्णीयरेखायै हरितपताकां प्रदर्शयिष्यति। प्रधानमन्त्री बेङ्गलूरुनगरे नगरीयसम्पर्कपरियोजनानां काम उद्घाटनं शिलान्यासं विधाय एकां सार्वजनिकसभामपि सम्बोधयिष्यति। श्रीमोदी 10,615,000,000,000 बेङ्गलूरु मेट्रोयानस्य तृतीयचरणस्य परियोजनानाम् आधारशिलां च स्थापयिष्यति। वायुसेनायाः प्रमुखः एयर चीफ मार्शल ए.पी. सिंहः प्रोक्तवान् यत् सिन्दूराभियानावधौ भारतेन पाकिस्तानस्य 5 युद्धविमानानि ध्वस्तानि। अद्य बेङ्गलूरुनगरे आयोजिते षोडशे एयर चीफ मार्शल एल.एम. कात्रे व्याख्याने वायुसेनायाः प्रमुखेण प्रोक्तं यत् भारतेन पाकिस्तानवायुसेनायाः 5 विमानानि सहैव एकम् अवाक्स् विमानञ्च ध्वस्तीकृतम्। Our air defense systems have done a wonderful job. The S-400 system, which we had recently bought, has been a game changer. The range of that system has really kept their aircraft away from their weapons like long-range glide bombs that they have. They have not been able to use any one of those because they have not been able to penetrate this system. वायुसेना प्रमुखेण विज्ञापितं यत् जेट् विमानानि तावत् 300 किलोमीटर मितात् दूरादेव निपातितानि। सः शाहबाज जैकबाबाद वायुपत्तनेषु भारतीयप्रक्षेपास्त्रैः कृतस्य आक्रमणस्यापि उल्लेखम् अकरोत्, यत्र F-16 सदृशानि विमानानि क्षतिग्रस्तानि अभवन्। We have indication of at least one AWC hangar and few F-16s which were under maintenance there. Apart from these, the SAGW systems, mostly from fighter aircraft are from S-400. We have at least 5 fighters confirmed killed and 1 large aircraft which could be either an ELINT aircraft or an AWC aircraft, which was taken on at a distance of about 300 kilometers. This is the actually largest ever recorded surface-to-air kill. संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः
आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज़ ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। भारतस्य रक्षानिर्यातः गतवर्षे 23 कोटिरूप्यकाणि सञ्जातम्। तेषां निर्यातः आगामिषु 3 वर्षेषु द्विगुणी भविष्यति इत्यनुमीयते। डायट इत्यस्य 14 दीक्षान्तसमारोहानन्तरम् अद्य पुणेनगरे वार्ताहरसम्मेलनं सम्बोधयन् रक्षा अनुसन्धान विकास विभागस्य सचिवः डॉक्टर समीर कामतः अवदत् यत् भारतीय रक्षा उपकरणानां मध्य पूर्व अफ्रीका दक्षिण एशिया देशेषु च प्रवर्धते। सः अवदत् यत् ब्राह्मोस क्षेपणास्त्रस्य लघुसंस्करण विकासस्य कार्यं प्रचलति। अपरत्र जोरावर टैंकस्य इत्यस्य विकासः अपि द्रुतगत्या प्रचलति। सः अवदत् यत् सिन्दूराभियानावधौ DRDO द्वारा विकसित उपकरणमाध्यमैः भारतीय सशस्त्र सैन्यबलेन साफल्यम् अधिगतम्। क्षेपणास्त्र उपकरण उत्पादनेषु पूर्णरूपेण आत्मनिर्भरतां प्राप्तुं रक्षा उद्योगेन शैक्षिकसंस्थाभिश्च सहयोगेन 15 उत्कृष्टकेन्द्राणि स्थापितानि सन्ति। प्रधानमन्त्रिणा नरेन्द्रमोदिना श्रावणपूर्णिमायाः शुभावसरे विश्वसंस्कृतदिवसस्य समेभ्यः देशवासिभ्यः शुभकामनाः प्रकल्पिताः। एकस्मिन् सोशल मीडिया सन्देशे श्रीमोदिना प्रकाशितं यत् संस्कृतं ज्ञानस्य अभिव्यक्तेश्च शाश्वतं स्रोतम् अस्ति। सहैव अस्य प्रभावः सर्वेषु क्षेत्रेषु द्रष्टुं शक्यते। तेनोदीरितं यत् विगते एकस्मिन् दशके सर्वकारेण संस्कृतस्य लोकप्रियतायै बहवः पदक्षेपाः सन्धारिताः। तत्र तावत् केन्द्रीयसंस्कृतविश्वविद्यालयानां संस्कृतशिक्षणकेन्द्राणां च स्थापनं, संस्कृतविद्वद्भ्यः अनुदानप्रदानं, पाण्डुलिपीनां प्राविधिकरणेन सम्बन्धितं ज्ञानभारताभियानम् इत्येतानि अभियानानि सम्मिलितानि सन्ति। प्रधानमन्त्रिणा विज्ञापितं यत् अनेन बहवः विद्यार्थिनः शोधकर्तारश्च लाभम् अवाप्नुवन्। तेन एतदपि प्रोक्तं यत् यदनेन प्रत्येकव्यक्तिनः सहयोगस्य महत्त्वं दृष्टिपथम् आयाति। उत्तराखण्डस्थ उत्तरकाशी जनपदस्य धराली हरसिलक्षेत्रयोः बृहत्स्तरे आपदुद्धरणकार्याणि जायमानानि सन्ति। विमानसेनाभिः आधुनिकप्रविधिना उपकरणैश्च रक्षाकर्मिणः रक्षाभियाने संलग्नाः सन्ति। एतावत् 57,000 जनाः रक्षाकर्मिभिः संरक्षिताः। आपत्प्रभावितयोः धराली हरसिलक्षेत्रयोः सेनायाः NDRF बलस्य, SDRF बलस्य, आरक्षकबलस्य, स्थानीयप्रशासनस्य च सहयोगेन तीर्थयात्रिणां, स्थानीयनिवासिनां च रक्षणार्थम् आपदुद्धारकार्यं जायमानमस्ति। आवश्यकसामग्र्यः उदग्रयानस्य माध्यमेन प्रभावितक्षेत्रेषु प्राप्यमानाः सन्ति। एतदतिरिच्य विद्युतजलस्वास्थ्यसेवा मार्गसम्पर्कप्रापणार्थं युद्धस्तरे प्रयासाः जायमानाः सन्ति। प्रधानमन्त्रिणा अद्य महात्मागान्धिनः प्रेरकनेतृत्वे भारत छोड़ो आन्दोलने सहभागीभूतेभ्यः समेभ्यः वीरेभ्यः आभारः प्रकटीकृतः। श्रीमोदिना कथितं यत् तेषां शौर्येण देशभक्तेः तादृशः अङ्गारकः प्रज्वालितः येन असङ्ख्याकाः जनाः स्वतन्त्रतायै एकीभूताः अभवन्। भ्रातृभगिन्योः उत्सवः रक्षाबन्धनम् अद्य अशेषे हि देशे पारम्परिकोत्साहेन हर्षोल्लासेन चानुष्ठीयते। अवसरेऽस्मिन् भगिन्यः स्वभ्रातुहस्ते रक्षासूत्रं बध्नन्ति, सहैव तेषां दीर्घायुष्याय च प्रार्थयन्ति। अत्रावसरे राष्ट्रपतिः द्रौपदी मुर्मुः, प्रधानमन्त्री नरेन्द्रमोदी च देशवासिभ्यः शुभकामनां प्रकल्पितवन्तौ। राष्ट्रपतिना प्रोक्तं यदयं महोत्सवः समाजे सद्भावम् एकतां च वर्धयति। सहैव भ्रातृभगिन्योः मध्ये प्रेम्णः विश्वासस्यापि प्रतीकः अयमुत्सवः वर्तते इति वार्ताः।